ಓಂ ಗುರುಭ್ಯೋ ನಮಃ ಇಷ್ಟೇ ಹೇಳೋಣ. ಓಕೆ, ಇಲ್ಲಿ ವಾಕ್ಯ ನೋಡಿ, ಆತ್ಮಾನಂ ಆತ್ಮಾಂತರತ್ವೇನ ನಿರ್ಮಿಮೀತೆ. ಆತ್ಮಾನಂ ಆತ್ಮಾಂತರ ಏತಾದೃಶ ಪ್ರಯೋಗ ಅನ್ಯತ್ರ ಕುತ್ರಚಿದಪಿ ಭಾಷ್ಯೇ ವಾ ಅನ್ಯತ್ರ ವಾ ನಾಗತಃ ಏವಂ ಕಿಲ. ಏತಾದೃಶ ಪ್ರಯೋಗ ಅನ್ಯತ್ರಾಪಿ ನಾಗತಃ. ಸಾಮಾನ್ಯವಾಗಿ ಈಶ್ವರಾತ್ ಜಗಜ್ಜಾಯತೆ ವಾಚಾರಂಭಣಂ ವಿಕಾರೋ ನಾಮಧೇಯಂ ಇತ್ಯಾದಿಕಮುಕ್ತಂ. ಈ ವಾಚಾರಂಭಣಂ ವಾಚಾ ಆರಂಭಣಂ ಇತ್ಯುಕ್ತೆ ಆರಭತೆ ಇತಿ ನಾರ್ಥಃ. ಆರಭತೆ ಇತ್ಯಪಿ ಅರ್ಥಃ ಗ್ರಹೀತುಂ ಶಕ್ಯತೆ, किन्तु भाष्यकारः तत्र आरम्भणम् इत्युक्ते आलम्बनम् इति रेफलकारयोः परिवर्तनेन व्यत्यासेन रेफः लकारस्थाने रेफ आगतम् इति मत्वा आरम्भणमिति आलम्बनम् इति मन्यन्ते. अन्ये वागालम्बनम् इत्येव मन्यन्ते. वाचारम्भणं नामधेयः. नो वाचारम्भणं वाक्यं किं तत् विकारः, विकारशब्दः अस्ति. वाचारम्भणो विकारः. अत्र विकारः इत्युक्ते रूपं. विकारशब्दस्य अर्थः प्रातीतिकं रूपं. तत् वाङ्मात्र आलम्बनम् ಅಂದರೆ वाङ्मात्रस्य आलम्बनेन वागालम्बनेनैव प्रतीयमानं रूपम् इत्यर्थः. यथा जलात् तरंगो वाङ्मात्रेण वाङ्मात्रम् अवलम्ब्य आलम्बनम् इत्युक्ते अवलम्बनं वाङ्मात्रम् अवलम्ब्य प्रतीयते. तथा सुवर्णे आभरणमपि वाङ्मात्रम् अवलम्ब्य प्रतीयते. तत्र प्रतीतिमात्रम् इत्यर्थः. वागारम्भणं वाङ्मात्र आरम्भणम् इत्युक्ते वाचारम्भणम् इत्युक्ते केवलं प्रातीतिकं वास्तविको नास्ति इत्येव अर्थः. प्रातीतिकम् इति एवम् अत्र वागारम्भणं वा अथवा वाचारम्भणम् इत्युच्यते. तत् सृष्टिः कथम् अभूत् इत्युक्ते वाचारम्भणम्, अथवा विवर्त उपादानकारणम् उच्यते. विवर्तं वा वाचारम्भणं वा कल्पितं वा इत्यादिकं यद्यदुच्यते तादृशवर्णनेन सृष्टिः कीदृशी इति स्पष्टं न भवति. किन्तु अत्र यथा वर्णितः अत्र कृतः वर्णनप्रकारः सृष्टिः कीदृशी इति स्पष्टं ज्ञायते. अत्र वर्णितप्रकारः कीदृशः इत्युक्ते आत्मानम् आत्मान्तरत्वेन आत्मानम् आत्मान्तरत्वेन यथा आकाशेन गच्छन्तमिव. आकाशेन गच्छन्तम् इति निर्मिमीते. आकाशेन गच्छन्तम् इति नावगच्छामि. आकाशेन गच्छन्तम् इति को अर्थः? कन्नडभाषायां किमपि उक्तम्? आकाशेन गच्छन्तमिव ओ आकाशेन गच्छन्तं तत् मायाविशब्देन संयोजनीयम्. इदु भाष्यकारस्य वचनानां इत् किमुच्यते अन्वयकठिनमेव. अथवा यथा विज्ञानवान् मायावी निरुपादानः. ओहो, आत्मानम् आत्मान्तरत्वेन करेक्ಟ್ ಹೊಂದುತ್ತದೆ. ಸೊ ಇದು ಆತ್ಮಾನಂ ಆತ್ಮಾಂತರತ್ವೇನ न आत्मविषयकः किन्तु मायावी विषयकः. आत्मानम् आत्मान्तरत्वेन इत्युक्ते आकाशेन गच्छन्तमेव इदु ಹೊಂದುತ್ತದೆ. युज्यते अयं प्रयोगः युज्यते. अधुना पुनरपि वदामि. अथवा यथा विज्ञानवान् मायावी. विज्ञानवान् इत्युक्ते बुद्धिमान्. किमुक्तं तत्र कन्नडभाषायां ब्रूहि? बुद्धिमान् एव करेक्ट्. विज्ञानवान् इत्युक्ते बुद्धिमान् मायावी.
मायाविनः सर्वेपि बुद्धिमन्तः एव भवन्ति, पुनरपि बुद्धिमान् इति किमर्थं? इन्द्रजालप्रदर्शनमेव बुद्धिमत्तायाः लक्षणं। बुद्धिं विना इन्द्रजालं कर्तुं न शक्नोति। अत एव विज्ञानवान् मायावी निरुपादानः इत्युक्ते उपादानकारणेन विना। यथा कुलालः कुम्भं यदा करोति, कुलालः घटं यदा करोति, स्वयं निमित्तकारणं भवति, मृच्च उपादानम्। ಅಂದರೆ ಸೋಪಾದಾನಃ ಘಟಂ ಸೃಜತಿ. ಸೋಪಾದಾನಃ ಇತ್ಯುಕ್ತೆ ಉಪಾದಾನಮಾದಾಯ ಮೃತ್ತಿಕಾಂ ಆದಾಯ ಘಟಂ ಸೃಜತೆ. ಅತ್ರ ತು ಅಯಂ ನಿರುಪಾದಾನಃ ಇತ್ಯುಕ್ತೆ ಉಪಾದಾನಂ ಕಾರಣಂ ವಿನಾ. ನಿರುಪಾದಾನಂ ಇತ್ಯುಕ್ತೆ ಉಪಾದಾನ ಕಾರಣಂ ವಿನಾ. ಉಪಾದಾನ ಕಾರಣಂ ವಿನಾ ಇತ್ಯುಕ್ತೆ ಆತ್ಮಾನಮೇವ ಉಪಾದಾನಂ ಕಾರಣಂ ಕರೋತಿ ಇತ್ಯರ್ಥಃ. अत्र निरुपादानः इति को अर्थः? उपादानकारणेन विना सृष्टिः कथं भवति? उपादानेन विना सृष्टिर्न भवत्येव। केवलेन निमित्तकारणेन सृष्टिः भवितुं शक्नोति किं? कुत्रचिदपि न भवति, न शक्यते कर्तुं। तर्हि अत्र निरुपादानः इति यदुक्तः तस्य अर्थः कः? निरुपादानः इत्युक्ते आत्मनः व्यतिरिक्तेन व्यतिरिक्तस्य व्यतिरिक्तेन उपादानेन रहितः। आत्मनो व्यतिरिक्तोपादानरहितः इत्यर्थः। निरुपादानः इत्युक्ते को अर्थः? आत्मनो व्यतिरिक्तेन उपादानेन रहितः अथवा व्यतिरिक्तोपादानेन रहितः। आत्मनो व्यतिरिक्तम् उपादानं नास्ति, स्वयमेव सृजति इत्युक्ते स्वयमेव उपादानं भवति, स्वयमेव निमित्तं च भवति इत्यर्थः। एवमेव खलु अत्र विज्ञानवान् मेधावी अत्र इन्द्रजालमधिकृत्य उच्यते। आदौ दृष्टान्तमेव उच्यते। दृष्टान्तमुक्त्वा यथा इति शब्देन दृष्टान्तः उच्यते। अनन्तरं पठ तथा इत्यनन्तरं यदुच्यते, तथा पूर्वकं यद्वाक्यमुच्यते तत् आत्मानमधिकृत्य उच्यते। अत्र तु यथा इत्यनन्तरं यदुच्यते तद् दृष्टान्तगतमुच्यते। एवं किल? यथा विज्ञानवान् मायावी इन्द्रजालिकः निरुपादानः इत्युक्ते आत्मनः पृथक्तया उपादानं नास्ति। आत्मनः पृथक् उपादानरहितः। तेन किं भवति? स्वयमेव उपादानमपि भवति इत्यर्थः। तदेव अत्र अग्रे उच्यते। निरुपादानः इत्युक्ते आत्मानमेव आत्मान्तरत्वेन। आत्मानमेव इत्यनन्तरं किञ्चित् तत्र काचन रेखा दत्ता, तदनपेक्षिता इति भाति। तत्र तु निरुपादान इत्यनन्तरं रेखा दातव्या। किमर्थं रेखा? निरुपादानस्य शब्दस्य अर्थः, निरुपादानशब्दस्य अर्थः आत्मानमेव आत्मान्तरत्वेन, आकाशे आत्मानमेव आत्मान्तरत्वेन इत्यर्थः। निरुपादानः इत्युक्ते आत्मनः अतिरिक्त उपादानरहितः सन् आत्मानमेव उपादानं कृत्वा आत्मानमेव यदा उपादानं करोति तर्हि कार्यं किं भवति? आत्मनः सकाशात् कार्यं क्रियते। आत्मानमेव उपादानं कृत्वा कार्यं करोति चेत् कीदृशं तत् कार्यं भवति? कार्यमपि आत्मैव भवति। यदा आत्मा उपादानं भवति कार्यमपि आत्मैव भवति। यदा उपादानम्, अत्र जलदृष्टान्तं पश्य। यदा उपादानं जलं भवति, जलस्य कार्यमपि जलमेव भवति, आत्मैव भवति। जलं यदा उपादानं भवति तस्य कार्यमपि जलमेव भवति।
एवं सुवर्णं यदा उपादानं भवति तस्य कार्यमपि सुवर्णमेव भवति। सुवर्णात् सुवर्णमेव, जलात् जलमेव। जलात् जलमित्युक्ते जलस्य प्रतीतिः। जलात् जलमेव जायते अन्ते जलात् जलं कथं जायते? जलात् जलस्य उत्पत्तिः कुत्रचिदपि न दृष्टा। सुवर्णात् सुवर्णस्य उत्पत्तिर्भवति किं? सुवर्णात् सुवर्णं कथम् उत्पद्यते? जलात् जलं कथम् उत्पद्यते? जलात् जलस्य उत्पत्तिः कुत्रचिदपि न दृष्टा लोके, कुत्रचिदपि न दृष्टा लोके। तादृशसृष्टिः न दृष्टा, जलात् जलस्य उत्पत्तिः। तर्हि जलात् जलं जायते इत्युक्ते जलमेव तिष्ठति, जलात् पदार्थान्तरं न भवति इत्येव अर्थः। जलात् जलमेव जायते इत्युक्ते जलात् पदार्थान्तरं न जायते, जलमेव रूपान्तरेण प्रतीयते, एवम् अवगन्तव्यम्। अतएव उपादानम् आत्मनो अन्यं नास्ति। निरुपादानः इत्युक्ते आत्मनो अतिरिक्तम् उपादानं नास्ति, स्वयमेव उपादानं भवति। यदा स्वयमेव उपादानं भवति स्वस्मात् स्वात्मानमेव जनयति। स्वस्मात् स्वात्मानमेव आत्मानमेव आत्मनः सकाशात् आत्मैव जायते। आत्मनः सकाशात् आत्मैव जायते इत्युक्ते आत्मानमेव आत्मान्तरत्वेन स्वयमेव रूपान्तरेण प्रतिभाति। यथा तत् कथं भवति? अत्र दृष्टान्तम् आकाशेन गच्छन्तमिव इति। इन्द्रजालिकः अत्र भूमौ भूमिष्ठः इन्द्रजालिकः एकः स्वयमेव आकाशे गच्छन्तमिव जनेभ्यो दर्शयति आत्मानं। आकाशेन गच्छन्तमिव स्वयं भूमिष्ठः भवति, पुनः आकाशेन दर्शयति। कथं दर्शयति इत्युक्ते आत्मानमेव दर्शयति। अस्य उदाहरणान्त अन्यः दृष्टान्तः अत्र अस्मिन् विषये दातुं शक्यते। यथा उपविष्टः पुरुषः यदा तिष्ठति, उपविष्टः आसीनः पुरुषः यदा निस्तिष्ठति निन्तुಕೊಳ್ತಾನೆ, नित्तिष्ठति कदा किं भवति? स्वयमेव रूपान्तरेण भाति। अथवा मुद्रा इत्युक्ते किञ्चित् मुद्रा वा किमुच्यते? नृत्यस्य मुद्रा, भंगी करेक्ट्, भंग्यन्तरेण, सत्यम्। आत्मनः भंग्यन्तरेण, भंग्यन्तरं तु आत्मैव स्वयमेव रूपान्तरेण प्रतीयते। तत्र अन्यः पदार्थः न जायते, पदार्थान्तरं न जायते, स्वयमेव भंग्यन्तरेण प्रतीयते। तथा आत्मानम् आत्मान्तरत्वेन इत्युक्ते भंग्यन्तरेण प्रतीयते। यथा आकाशेन गच्छन्तमिव निर्मिमीते। ऐन्द्रजालिकः भूमिष्ठः सन् अनन्तरम् आकाशे तत् किमुच्यते? आकाशे भाष्यकारः पुनः उदाहरति। भाष्यकारकाले एतादृशः कुर्वन् आसीत् इति उक्तं। किं तत् माण्डुक्यभाष्ये अस्ति। पूर्वम् उक्तं किं मया? आदौ रज्जुं क्षिपति आकाशे, रज्जुम् आकाशे क्षिपति, क्षिप्त्वा पुनः तत् रज्ज्वा आकाशम् आरोहति, रज्ज्वा आकाशम् आरोहति, आरुह्य तत्र कुत्रचित् तिष्ठति, केनचित् युद्धं करोति, केनचित् युद्धं कृत्वा तत्र पराजितः भूमौ पतति। भूमौ पतति, मृतः सन् भूमौ पतति। अनन्तरं दृष्टे सति अयम् अत्रैव तिष्ठति। एवं ಇದಕ್ಕೆ किमपि माण्डुक्यभाषायां किं रोप् ट्रिक् इति आधुनिकाः वदन्ति आङ्ग्लभाषायां। ब्रिटिश् जनानां ब्रिटिश् पालनकाले, आङ्ग्लेयानां पालनकाले भारतदेशे सा
सा माया आसीदिति जना वदन्ति। ब्रिटिश् जनैः दृष्टमिति, ब्रिटिश् जनैः दृष्टं तादृश ऐन्द्रजालिकप्रयोगः, ऐन्द्रजालिकक्रिया भारतदेशे आसीत्। ते ब्रिटिश् जनाः तद्दृष्ट्वा आश्चर्यचकिताः अभवन्निति तैर्लिखितं तेषां ग्रन्थेषु। ते एवम् आसीत्। सो एवम् आत्मानम् आत्मान्तरत्वेन आकाशेन च गच्छन्तम् इति। पुनरपि पश्य, आत्मानं कथं जनयति इत्युक्ते आकाशेन गच्छन्तम् आत्मान्तरत्वेन। पश्य, पूर्णम् सर्वमपि एकमेव वाक्यमिति। ಅಂದರೆ ಆಕಾಶೇನ ಗಚ್ಚಂತಂ ಆತ್ಮಾಂತರತ್ವೇನ ನಿರ್ಮಿಮೀತೆ ಯಥಾ ನಿರ್ಮಿಮೀತೆ ಇತ್ಯುಕ್ತೆ ಕೇವಲಂ ಪ್ರತೀತಿಂ ಜನಯತಿ ವಸ್ತುತಃ ನ ಕಿಂಚಿತ್ ಜಾಯತೆ ಇತ್ಯೇವ ಅರ್ಥಃ। ಪ್ರತೀತಿ ಮಾತ್ರಂ ಜಾಯತೆ ತಥಾ ಸರ್ವಜ್ಞೋ ದೇವಃ ಸರ್ವಶಕ್ತಿಃ ಮಹಾಮಾಯಃ ಆತ್ಮಾನಮೇವ ಆತ್ಮಾಂತರತ್ವೇನ ಜಗದ್ರೂಪೇಣ ನಿರ್ಮಿಮೀತೆ। ಅತ್ರ ಜಗನ್ನಾಮ ನಾಸ್ತಿ, ಪರಮಾತ್ಮೈವ ಆತ್ಮಾಂತರತ್ವೇನ ಸ್ವಕೀಯ ರೂಪಾಂತರೇಣ ಜಗದ್ರೂಪೇಣ ನಿರ್ಮಿಮೀತೆ ಇತಿ ಯುಕ್ತತರಂ। ಅನೇನ ಆತ್ಮನಃ ಆತ್ಮಾಂತರತ್ವೇನ ಇತಿ ಪ್ರಯೋಗಃ ವಿಷಯಂ ಸ್ಪಷ್ಟೀಕರೋತಿ। ಏವಂ ಚ ಸತಿ ಕಾರ್ಯಕಾರಣ ಉಭಯ ಅಸದ್ವಾದ್ಯಾದಿ ಪಕ್ಷಾಃ, ಅಸದ್ವಾದ್ಯಾದಿ ಅಥವಾ ಅಸದ್ವಾದಿ ಶ್ರೀಚರಣೈರುಚ್ಯತೆ ತತ್ರ ವಾದ್ಯ ಆದಿಪದಂ ಅನಪೇಕ್ಷಿತಂ ಅಸತ್ವಾದಿ ಪಕ್ಷಃ ಇತ್ಯೇತೇನೈವ ಅಲಂ ಇತಿ। ಅಸದ್ವಾದಿ ಪಕ್ಷಾಶ್ಚ ನ ಪ್ರಸಜ್ಜಂತೆ, ಪ್ರಸಂಗೋ ನ ಭವತಿ, ಸುನಿರಾಕೃತಾಶ್ಚ ಭವಂತಿ ಇತಿ। ಏತದ್ ವಾಕ್ಯಂ ಅಧಿಕೃತ್ಯ ಪುನಃ ಶ್ವ ವಕ್ಷ್ಯಾಮಃ ವಿಸ್ತರೇಣ। ಅನೇನ ಸಮಾಪಯಾಮಿ। ಓಂ ಶಾಂತಿಃ ಶಾಂತಿಃ ಶಾಂತಿಃ। ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ। ಹರಿ ಓಂ ತತ್ಸತ್।